सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलं पुरुषयेवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषाणः यदन्येनातिरोहति एतावानस्य महिमा अतो ज्यायादिश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौतैत् पुरुषः पादोऽस्येहाववात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अपि तस्मात् विराड जायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मयुग्मशरदविः सप्तास्यासन् परिदयः त्रिसप्तसमिदः कृताः देवा यद्यज्ञन्तन्वानाः अबध्नन् पुरुषं पशुं तञ्यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रसः देवा अयजन्त साध्यारषयश्च ये तस्मात् यज्ञात् सर्वभूतः सम्भृतं प्रषदाज्यं पशुगष्टागश्चक्रे वायव्यान् आर्दन्यान् ग्राम्याश्चये तस्मात् यज्ञात् सर्वभूतः ऋषस्सामानि जग्निरे छन्दागुंसि यज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादस्म अजायन्त ये केशो मया ददः गावो यज्ञरे तस्मात् जाता अजावयः यत्पुरुषं व्यददुः कदिदाव्यकल्पयन् मुखं किमस्य कौ बाहू गावो रूपादावुच्यते ब्राह्मणो मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः तद्व्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य दीनः नामानि कृत्वा विवदन्यदास्ते दाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तश्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् वेहनाकं महिमानः सजन्ते यत्र पूर्वेशाद्याश्यन्ति देवाः अद्य सम्भूतः पृथिव्यैरसा आच्छा विश्वकर्मणः समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यातपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुषाय ब्राह्मये
यस्त्वैवं ब्राह्मणो विद्यात् यस्य देव अषण्वशे ह्रीश्चते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्मिनौ व्यात्तम् इष्टं मणिषाणा अमुं मणिषाणा सर्वं मणिषाणा